अयोध्याकाण्डं सर्गं 63। प्रतिबुद्धो मुहूर्तेन शोकोपहतचेतनः अथ राजा दशरथश्चिन्तामभ्यवपद्यत रामलक्ष्मणयोश्चैव विवासाद्वासवोपमम् आविवेशोपसर्गस्थं तमः सूर्यमिवासुरं सभार्यो निर्गते रामे कौसल्यां कोसलेश्वरः विवक्षुरसितापाङ्गीं स्मृत्वा दुष्कृतमात्मनः स राजा रजनीं षष्ठीं रामे प्रव्राचिते वनम् अर्धरात्रे दशरथः संस्मरन् दुष्कृतं कृतं स राजा पुत्रशोकार्तस्मृत्वा दुष्कृतमात्मनः कौसल्यां पुत्रशोकार्तामिदं वचनमब्रवीत् यदा चरति कल्याणि शुभं वा यदि वा शुभं तदेव लभते भद्रे कर्ता कर्मजमात्मनः गुरुलाघवमर्धानामारम्भे कर्मणां फलं दोषं वा यो न जानाति स बाल इति होच्यते कच्चिदाम्रवणं चित्वा पलाशांश्च निषिञ्चति पुष्पं दृष्ट्वा फले गृध्नुः स शोचति फलागमे अविज्ञाय फलं यो हि कर्मत्वेवानुधावति न शोचेत् फलवेलायां यथा किं शुकसेचकः सोऽहमाम्रवणं चित्वा पलाशांश्चन्यषेचयं रामं फलागमे त्यक्त्वा पश्चाच्चोचामि दुर्मतिः लब्धशब्देन कौसल्ये कुमारेण धनुष्मता कुमारशब्दवेधीति मया पापमिदं कृतं तदिदं मेऽनुसम्प्राप्तं देवि दुःखं स्वयं कृतं सम्मोहादिव बालेन यदा स्यान् द्रक्षितं विषम् यथान्यः पुरुषः कश्चित् पलाशैर्मोहितो भवेत् एवं मयाप्यविज्ञातं शब्दवेद्यमयं फलं देव्यनूठा त्वमभवो युवराजो भवाम्यहं ततः प्रावृडनुप्राप्ता मम कामविवर्धनी उपास्य हिरसान् भौमां स्तप्त्वा च जगदं शुभिः परेताचरितां भीमां रविराविशदे दिशम् उष्णमन्तर्दधे सद्यः स्निग्धा ददृशिरेखनाः ततो जगृषिरे सर्वे भेगसारङ्गबर्हिणः क्लिन्नपक्षोत्तरास्नादा कृच्छ्रादिवपदत्रिणः वृष्टिवादावधूताग्रान् पादपानभिपेदिरे पतितेनाम्भसाच्छन्नः पदमानेन चासकृत् आबभौ मत्तसारङ्गस्तोयराशिरिवाचलः पाण्डरारुणवर्णानि स्रोतांसि विमलान्यपि शुश्रुवुर्गिरिधातुभ्यः सभस्मानि भुजङ्गवत तस्मिन्नदिसुखे काले धनुष्मानि शुमान् रथि व्यायामकृतसङ्कल्पः सरयूमन्वगां नदीं
निपाने महिषं रात्रौ गजं वाभ्यागतं नदीं वन्यं वा श्वापदं किञ्चिज्जिकां सुरजितेन्द्रियः अथान्धकारे त्वश्रौषं जले कुम्भस्य पूर्यतः अचक्षुर्विषये घोषं वारणस्येव नर्दतः तदोहं शरमुद्धृत्य दीप्तमाशीविषोपमं शब्दं प्रतिगजप्रेप्सुरभिलक्ष्यत्वपातयम् अमुञ्चं निशिदं बाणमहमाशीविषोपमं तत्र वागुषसि व्यक्ता प्रादुरासीद्वनौकसः हाहेदि पततस्थो ये बाणाभिहतमर्मणः तस्मिन्निपतिते बाणे वागभूत्तत्र मानुषी कथमस्मद्विधे शस्त्रं निपतेतु तपस्विनि प्रविविक्तां नदीरात्रावुदाहारोहमागतः इषुणाभिहदः केन कस्य वा किं कृतं मया ऋषेह्यं न्यस्तदण्डस्य वने वन्येन जीवतः कथं नु शस्त्रेण वधो मद्विधस्य विधीयते जडाभारधरस्यैव वल्कलाजिनवाससः को वधेन ममार्थी स्यात् किं वा स्यापकृतं मया एवं निष्फलमारब्धं केवलानर्थसंहितं न कश्चित् साधु मन्येत यथैव गुरुतल्पगः नाहं तथानुशोचामि जीवितक्षयमात्मनः मातरं पितरं चोभावनुशोचामि मद्वधे तदेतन्मिथुनं वृद्धं चिरकालभृदं मया मयि पञ्चत्वमापन्ने कां वृद्धिं वर्तयिष्यति वृद्धौ च मातापितरावहं चैकेषुणाहतः केन स्म निहताः सर्वे सुबालेनाकृतात्मना तां गिरं करुणां श्रुत्वा मम धर्मानुकाङ्क्षिणः कराभ्यां सशरं चापं व्यथितस्यापतद्भुवि तस्याहं करुणं श्रुत्वा निशिलालपतो बहु सम्भ्रान्तः शोकवेगेन भृशमासं विचेतनः तं देशमहमागम्य दीनसत्त्वः सुदुर्मनाः अपश्यमिषुणातीरे सरैवास्तापसंहतम् अवकीर्णजडाभारं प्रविद्धकलशोदकम् पांसुशोणितदिग्धाङ्गं शयानं शरपीडितं समामुद्वीक्ष्य नेत्राभ्यां त्रस्तमस्वस्थचेतसम् इत्युवाच वचक्रूरं दिधक्षन्निव तेजसा किं तवापकृतं राजन् वने निवसदा मया जिहीर्षुरम्भो गुर्वर्थं यदहं ताडितस्त्वया एकेन खलु बाणेन मर्मण्यभिहदे मयि द्वावन्धौ निहतौ वृद्धौ माता जनयिता च मे तौ कथं दुर्बलावन्धौ मत्प्रदीक्षौ पिपासितौ चिरमाशाकृतां तृष्णां कष्टां संधारयिष्यतः न नूनं तपसो वास्ति फलयोगश्रुतस्य वा पिता यन्मां न जानाति शयानं पतितं भुवि जानन्नपि च किं कुर्यादशक्तो
शक्तिरपरिक्रमः भिद्यमानमिवाशक्तस्त्रादुमन्यो नगो नगं पिदुस्त्वमेव मे गत्वा शीघ्रमाचक्ष्वराघव न त्वामनुदहेत् क्रुद्धो वनं वह्निरिवैधितः इयमेकपदी राजन् यतो मे पितुराश्रमः तं प्रसादय गत्वा त्वं न त्वां स कुपितः शपेद विशल्यं कुरु मां राजन् मर्म मे निशितः शरः रुणद्धिमृदुसोत्सेधं तीरमम्बुधरो यथा सशल्यक्लिश्यते प्राणैर्विशल्यो विनशिष्यति इति मामविषच्चिन्ता तस्य शल्यापकर्षणे दुःखितस्य च दीनस्य मम शोकातुरस्य च लक्षयामास हृदये चिन्तां मुनिसुतस्तदा ताम्यमानं समां कृच्छ्रादुवाच परमार्थवद सीदमानो विवृताङ्गो वेष्टमानो गतः क्षयं संस्तभ्य शोकं धैर्येण स्थिरचित्तो भवाम्यहं ब्रह्महत्या कृतं पापं हृदयादपनीयतां न द्विजातिरहं राजन् मा भूते मनसो व्यथा शूद्रायामस्मि वैश्येन जातो जनपदाधिप इत्येवं वदधः कृच्छ्राद् बाणाभिहतमर्मणः विघूर्णतो विचेष्टस्य वेपमानस्य भूतले तस्य त्वात्ताम्यमानस्य तं बाणमहमुद्धरं समामुद्वीक्ष्य संत्रस्तो जहौ प्राणांस्तपोधनः जलार्द्रगात्रं तु विलप्य कृच्छ्रान्मर्मव्रणं सन्ततमुच्वसन्तं ततः सरय्वां तमहं शयानं समीक्ष्य भद्रेऽस्मि भृशं विषण्णः इति अयोध्याकाण्डे 63तमः सर्गः।